कामश्रावणो नरः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृद्युगावत्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपस्य सहस्रजितनन्तयत् विश्वो विशिष्टशिष्टेष्टशिखण्डीनौषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रदितप्राणप्राणदो वासवानुजः अपानिधिरधिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः सौरिजनेश्वरः अनुकूलः सतावत्तः पद्मे पद्मनिवेक्षणः पद्मनाभो रविन्द्राक्षः पद्मगर्भः शरीरभृत् महर्षिरूपो वृद्धात्मा महाक्षो गरुडध्वजः अतुलस्य नभो भीमः समयज्ञो हरिर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समनिन्द्रयः वीक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमितासनः उद्भवक्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्था